ओ- ॐ श्री गुरुभ्यो नमः। हरिः ओम्। शुक्लांभरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। पीताम्बरं करवीर पीताम्बरं करविराजित शङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षट्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्नः पाण्ड्यखण्डादिराजः त्वद्भक्तात्मा चन्द्रनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामं कुम्भोद्भूतिः सम्भृतः क्रोधभारः स्तब्धात्मा त्वं हस्ति भूयं भजेति शप्ता शप्तात्वैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्स्मृतिव्यक्तिधन्या धन्यम् दुग्धाम्भोधिर्मध्यभाजित्रिकूटे क्रीडञ्छैले यूथपो यौवशाभिः सर्वान् जन्तूनत्यवर्तिष्ठ शक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्थिम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदान प्रजानन् कदाचित् शैलप्रान्ते घर्मतानस्तरस्यां यूथः सार्थं त्वत्प्रणुन्नोभिरेमे हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदो हि स्वकानां त्वत्सेवाया वैभव दुर्निरोधं दुर्निरोधं युध्यन्तन्तौ वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यो व्यधास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्ठम् श्रोत्रं श्रेष्ठं सोऽन्व्यगादीत् परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाहमित्यप्रपे प्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् ताक्ष्यारूढः प्रेक्षितो भूः पुरस्तात् हस्तीन्द्रन्तं हस्तपद्मेन धृत्वा चक्रेण त्वन्नक्रचक्रौ व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ती त्वत्सारूप्यं प्राप्य देदीप्यते स्म एतद्वृत्तन्ताञ्च माञ्च प्रगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वेनं तेन सार्धं गतस्त्वं धिष्ण्यौ विष्णो पापि वातालयेश इति श्रीमन्नारायणीये नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।
अथ सप्तविंशतितमं दशकं क्षीराब्धिमथने कूर्मावतारवर्णनम् दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्र नागे नागेन्द्रेण प्र नागेन् नागेन्द्रप्रतिमृदिते शशापचक्रं चक्र काक्षान् काक्षान्तिस्त्वदितदेव देवतांशजानां शापेन शापेन प्रथितजरे धनिर्जरेन्द्रे देवेष्व्य जितेषु निष्प्रभेषु शर्वाध्याः कमलजमेत्य सर्वदेवाः निर्वाणप्रभव समं भवन्तमापुः ब्रह्माद्यैस्तुतमहिमा चिरन्तदानीं प्रादुष्ट्यन् वरदपुरः परेण धाम्ना हे देवादिति च कुलैर्विधाय सन्धिं पीयूषं परमथतेति पर्यशास्त्वं सन्धानं कृतवती दानवैः सुरौघे मन्दानन्नयति मन्दानन्नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वौ विनिहितवान् पयः पयोधौ आधाय द्रुतमथवा सुकिंवरत्रां पाथोधौ विनिहित सर्वबीजजाले प्रारब्धे मथनविधौ सुरासुरैस्तैः व्या व्याजात्वं भुजगमुखे करोत्सुरारीन् क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतर भारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषी कमठतनुं कठोरपृष्ठां वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्बोधे कुहरगतेन वश्मना त्वं निर्मग्नं क्षितिधरनाथमुन्निनेथा उन्मग्ने झटिति तथा धराधरेन्द्रे निर्मेधुर्दृढमिह सम्मदेन सर्वे आविश्यद्वितयगणेऽपि सर्पराजे वैवश्वन् परिशमयन्न वृद्धस्तान् मद्गिरीन्द्रन्यस्तैकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदात् उद्भ्रान्तान्नुनुवुरुपात्त पुष्पवर्षाः दैत्योघे भुजगमुखा नीलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात् तव किल देववारिवाहाः प्रावर्षन्नमरगणान्न दैत्यसङ्घान् उद्भ्राम्यद्भहुतिमि नक्रचक्रवाले तत्राब्धौ चिरथितेऽपि निर्विकारे एकस्त्वङ्करयुगकृष्टसर्पराजः सम्राजान् पवनपुरेश पाहि रोगात् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ अष्टाविंशत्तमं दशकम्
अमृतमथने कालकूटादुत्पत्तिवर्णनं लक्ष्मी अमृतोत्पत्तिवर्णनं च लक्ष्मी स्वयंवरवर्णनं गरलन्तरलाननं पुरस्तात् जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थम् विमतस्थु सुरेषु तेरेषु जाता सुरभिस्तामृषिषुण्वधात्रिधामन् हयरत्नमभूतभे हयरत् हयरत्नमभूतते भरत्नं दुतरुश्चापसरसु सरसस्सुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य याविलोलः सकलोऽपि स्पृहयां बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकाव्यतारी सकलोपहृताभिशेषनीयैः नीयैः ऋषयस्थां श्रुतिगीर्भिरभ्यसिञ्चन् अभिषेकजलानुपातिमुग्धत्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचयपहारप्रमुखैस्ताममरादयोन्वभूषन् वरनस्रजमात्तभृङ्गनादां ददती सा कुचकुम्भमन्दयाना पदसिञ्जितमञ्जुनूपुरा त्वं कलितौ व्रीलविलासमाससादा गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये विहिता त्वय्यनयापि दिव्यमाला उरसा तरसा ममानिथैनां भुवनानां जननीमनन्यभावां त्वदुरो विलसत्तदीक्षणश्रीपरिपृष्ट्या परिपुष्टमानपुष्पम् अतिमोहनविभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमदास्त्वमेनामतिसम्माननया महासुरेभ्यः तरुणाम्बुधसुन्दरस्तदा त्वं ननु धन्वन्तरिरुद्धितोऽम्बुराशे अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हरमारुमतालयेषा नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकोनत्रिंशत्तमं दशकं देवानाममृतोत्फललब्धिप्रकारवर्णनम् उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सद्यस्तिरोदधितदेव भवत्प्रभावात् उद्यत्स्वयूच्य कलहादिति च बभूवुः श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरान् त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलः प्रतिययुत्स्वदुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामित्यारूढरागविषान्नभि
अचतो मून् विश्वेश्वते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानीः मोदा सुधा कलशमेषु ददत्सु सा त्वं दुश्चेष्टितं मम सहध्वमिब्रुवाण ब्रुवाण पङ्क्तिप्रभेदविनिवेशितदेव दैत्याः लीलाविलासगतिभिः समुद्धासुद्धान्ताम् अस्मास्वीयं प्रणयिनीत्यसुरेषु तेषु जोषं स्थितेष्वथ समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्थः परिपीतसुधाव्यलावीः त्वत् त्वत्तत्सुधाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेऽथ मूर्च्छतिरने बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिह आसीः त्वं कालनेमिमथ मालिमुखान् जघन्था शक्रो जघान बलिजम्बुबलान् सपाकान् शुष्कार्थदुष्करवधे नमुचौ चलूने फेनेन नारदगिरान्यरुणोरनन्त्वं योषा वपुर्दनुजमोहनमोहितं श्रुत्वा विलोकनकुतूहलान् महेशः भूतैः समं गिरिजया च गतः पदन्ते श्रुत्वा ब्रवीदभिमतं त्वमिथोत्तिरोधाः आरामश्रीमणि च कन्दुकघातलीलालोलायमाननयनं कमनीं मनोज्ञां त्वामेष वीक्ष विगलद्वसनां मनोभूवेगादनङ्गरिपुरङ्गसमालिलिङ्गां भूयोऽपि विद्रुतवतीमुपधाव्य देवः वीर्यप्रमोक्षविकसत्परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै त्वामववातनिकेतनाथाम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ त्रिंशत्तमं दशकं वामनावतारवर्णनम् शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुः क्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीनसुरान् त्रिलोकीन् चक्रे वशेष तव चक्रमुखादभीतः पुत्राट्टिदर्शनवशाददितिर्विषण्णा त्वं काश्यपन्नि च पतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि पयोव्रताख्यं साद्वादशाहमचरत् त्वयि भक्तिपूर्णाम् तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुज वपुः स्वयमाविरासीः नम्राञ्चतामिह भवत्तनयो भवेयं गोप्यम् अदीक्ष्यनमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निदधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूत च प्रकट वैष्णव दिव्यरूपं साद्वादशी शरण पुण्यदिने भवन्तं पुण्याश्रमन्तमभिवक्षति पुष्पवत्रैः हर्षाकुले सुरकुले कृततुर्यघोषे भद्वाञ्जलिं जय जयेति नुतः पितृभ्यां त्वन्तक्षणे पटुतमौ वटुरूपमाधाः तावत् प्रजापतिमुखैरुपनीयमौञ्जीदण्डाजिनाक्षवलयादिभिरच्यमानः
देदीप्यमानवपुरीशकृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भाविमहिमोचितगौरवं प्राव्यावृण्वतेन धरणीं चलयन्न यासीः चित्रं परोष्मतिरनर्थविवादधानः दण्डं च दानवजनेष्विव सन्निधातुम् तान्नर्मदोत्तरतटे हयमेधशालाम् आशेदुषित्वयि च त्वयि रुचा तव रुद्धनेत्रैः भाष्वान् किमेष दहनोऽनु सनत्कुमारः योगीनु कोऽयमिति शुक्रमुखैः शशङ्के आनीतमाशुभृगुभिर्महसा अभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिनिज्य पादौ तत्तोयमन्वधुतमूर्धनितीर्थतीर्थं प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वेशतोनु तदिदिन्दिजितोऽपि लेभे यत्ते पदाम्बुगिरिशश्वशिरोभिलाल्यं सत्त्वौ विभो गुरुपुरालयपाल येथा नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अत एकत्रिंशत्तमं दशकं बलिदर्पहरणवर्णनं प्रीत्या दैत्यस्तव तनुमः प्रेक्षणात् सर्वथापि त्वामाराध्यन्न जित त्वामाराध्यन्न न जितरचयन्नञ्जलिं सञ्जगाद मत्तः किन्ते समभिलषितौ विप्रसूनो वदत्वं वित्तं भक्तं भुवनमवनि वापि सर्वं प्रदास्ये तामक्षीणां मुपाकर्ण्यकारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रया परिमितां प्रार्थयामासिथत्वं सर्वं देहीति तु निगदिते कस्य महास्यन्यवात् विश्वेशं मां त्रिपदमिह कीयाचसे बालिशस्त्वं सर्वां भूमिवृणु किममुनेत्यालपत्वां सदृप्यन् यस्मादर्पात् त्रिपदपूर्त्या क्षमः क्षेपवादान् बन्धन् च सावगामदत्त दर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येदित्युक्तेऽस्मिन् वरद भवते दातु कामेऽथतोऽयं दैत्याचार्यस्तव तव खलु परीक्षार्थिनः प्रेरणार्थं देयं हरिरयमिति व्यक्तमेवा बभाषे याचत्वेयै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशक्तोऽपि दैत्यः विन्ध्यावल्या निजदयिता तया दत्तपाद्याय तुभ्यं चित्रं सकलमपि सः प्रार्पयत्तोय पूर्वं निस्सन्देहं दितिकुलपतौ त्वय्यशेषर्पणन्तत् व्यातन्वाने मुमुचुर्ऋषयः सामराः पुष्पवर्षं दिव्यं रूपं तव च ददितं पश्यतां विश्वभाजम् उच्चैरुच्चैरवृद्धदवधीकृत्य विश्वाण्डभाण्डं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डितोयैरचितपुनाद्यज्जलौ विश्वलोकान्
हर्षोत्कर्षात् बहु सुबहुनृते केचरैरुत्सवेऽस्मिन् भेरीन्निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धाः भवदनुचरैः सङ्गता भङ्गमापन् कालात्मा यौ वसति पुरतो यद्वशात् प्रार्जिता स्मः किवो युद्धैरिति बलिगिरा तेथौ पातालमापुः पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः तार्तीकन्दी च मम पदं किन्न विश्वेश्वरोऽसि पाठं पादं मूर्ध्न प्रणय भगवन्नित्यकम्पौ वदन्तं प्रह्लादस्त्वं स्वयमुपगतो मानयन्नस्तवीत्वम् दर्पोच्चित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयीव सवत्वं च पश्यात् मत्स्यायुज्यं भज च पुनरित्यन्वगृह्णान् गृह्णा बलिन्तं विप्रै सन्तानितमखवरः पाहि वातालयेश नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनम् पुरा हयग्रीवमहासुरेण षष्ठान्तरातोऽद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखधृतेषु वेदेष्वधित्स किल मत्स्यरूपं सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले त्वत्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यत अदृश्यथः कश्चन बालमीनः क्षिप्तञ्जले त्वाञ्च चकितौ विलोक्य निन्नेम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीं च कूपं वापीं सरश्चानशिषे विभो त्वं योगप्रभावाद्भवदाज्ञयैव नीतस्त्वतस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमुपारवारिन् युद्घूर्णमानशरणय्ययौ त्वां धारान्त्वदादेशकरीमुवाप्तान्नौ रूपिणी मारुरुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् झषाकृतिं योजनलक्षदीर्घं दधानमुच्चैस्तरते च संस्त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्सुङ्गशृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परं चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तं वैवस्वताख्यं हनुमादधानः क्रोधाद्धयग्रीवमभिद्रुतो भूः त्वत्शृङ्गशृङ्गक्षतवक्षरन्तम् निपात्य दैत्यन्निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे दधानः प्रभञ्जनागारपते
प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम 32तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते।